शिवप्रातः स्मरणे स्तोत्रम् प्रातः स्मरामि भवभीतिं हरं सुरेशं गङ्गाधरं रसवाहनम् अम्बिकेशं खड्वाङ्गशूलवरदाभयहस्तमीशं संसारिणोऽहरम् औषधं मदतीयम् प्रातः नमामि गिरिशं गिरिजार्धदेहं सर्गैः स्थितिप्रलयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगहरम् औषधं मदतीयम् प्रातः भजामि शिवमेकमनन्तमाद्यं वेदान्तबीजमनघं पुरुषं महान्तं नामादिबीजरहितं च विकारशून्यं संसाररोगहरम् औषधं मदतीयम् प्रातः समुत्थाय शिवं विचिन्त्य श्लोकात्रय येनुदिनं पठन्ति वेदो प्रजातं बहुजन्म सञ्चितं हित्वा पदं यान्ति तदेव शम्भो।